अनन्तकृष्ण अष्टकम् श्रीभूमिनीलापरिसेव्यमानमनन्तकृष्णं वरदाख्यविष्णुम् अगोगविद्वंसकरं जनानामगं हरेशं प्रभजे सदाहं तिष्ठं स्वधिष्णे परितो विपश्यन्नानन्दयन् स्वानभिराममूर्त्या योगं हरग्रामजनान् पुनीते ह्यनन्तकृष्णं वरदेशमीडे भक्तान् जनान् पालनदक्षमेकं विभुं श्रिया स्तिलिशतनुं महान्तं सुपर्णपक्षोपरिरोचमानमनन्तकृष्णं वरदेशमीडे सूर्यस्य कान्त्या सदृशैर्विराजद्रन्ने समालङ्कृतवेषभूषं तमो विनाशाय मुहुर्मुहुस्त्वा मनन्तकृष्णं वरदेशमीडे अनन्तसंसारसमुद्रतारनौकायितं श्रीपतिमाननाब्जम् अनन्तभक्तैः परिदृश्यमानमनन्तकृष्णं वरदेशमीडे नमन्ति देवाः सततं यमेव किरीटिनं गदिनं चक्रिनं तं वेकानसैः सूरिभिरर्चयन्तमनन्तकृष्णं वरदेशमीडे तनोति देवः कृपया वरान् यश्चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षमनन्तकृष्णं वरदेशमीडे कृष्णं नमस्कृत्य महामुनीन्द्राः स्वानन्दतुष्टा विगतान्यवाचाः तं स्वानुभूत्यै भवपाद्यवन्दमनन्तकृष्णं वरदेशमीडे अनन्तकृष्णस्य कृपावलोकादगं हरग्राम जदीक्षितेन सुसूक्तिमालां रचितां मनोज्ञां गृह्णाति देवो वरदेशविष्णुः।